गुरुपासता सर्वेभ्यः श्री वैष्णवेभ्यो महाभागवतेभ्यो नमः। अशेषे परिषद् भवत्पादमूले मया समर्पिता इमां सौवर्णे दक्षिणां यत्किञ्चिदभ्योक्त दक्षिणां अविस्वीकृत्य अत्रोपविष्टानां एतेषां भगवद्भागवत आचार्याणां सन्निधौ विज्ञापनं मया क्रियते क्रियमाणं विज्ञापनम् अवधानेन श्रूयताम्। अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य अजेय प्रच्चनीक कल्याण गुणैकदानस्य अपार कारुण्य सौशील्य वात्सल्य औदार्य ऐश्वर्य सौंदर्य महोदरी जगत्कुटुम्बिनः जगद्रक्षणार्थम् अवतीर्णस्य श्री लक्ष्मी नृसिंहस्वामिनः नित्य कल्याण महोत्सवाङ्गत्वेन स्वस्ति पुण्याः वाचन विश्वक्सेनाराधन महोत्सवाश्च निर्विघ्नाः निर्वच्छिन्नाश्च भूजासुरति भवन्तो महन्तोऽनुगृह्णन्तु। मम च कल्याण महोत्सवाङ्गं तत्तत् कर्म कर्तुं योग्यता सिद्धिम् अनुगृह्णन्तु भवन्तः। योग्यता सिद्धिरस्तु भागवतोत्तमैः अनुज्ञातः अनुगृहीतः शासने विश्वरूपः प्रजो वन्दे तानो वन्दे सतोर्जुन सुभानाखेरुला लक्ष्मणोदस्सुरेलु अयं मुहूर्तस्सु मुहूर्तोऽस्तु हरीणां कुरुम्बोरुमितिरा गृहमेदिनं पाञ्चरात्रप्रवक्तारं वन्दे नारायणं प्रभुं विश्वक्सेनं तथा दाक्षं भारद्वाजं कपिञ्जलं शिष्टानि मुनीन्